वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओ अद्यतनः पाठः। इतः पूर्वम् अस्माभिः वर्णमाला दृष्टा। गतावसरे गतपाठे वर्णमालायाः अध्ययनं कृतम्। संस्कृते वर्णमाला कथमस्ति इति एवञ्च माहेश्वरसूत्राणि कानि इति विषये अस्माभिः आलोचना कृता। तर्हि एतानि माहेश्वरसूत्राणि सन्ति। एतानि आदाय एव अस्माकम् अग्रिमं प्रकरणं तत् प्रकरणं च किमिति चेत् किञ्चित् प्रत्याहार निर्माण इति विषयः वर्तते। तदर्थम् एतानि सूत्राणि आवश्यकानि सन्ति। अत्र प्रत्याहारः कः इति यतोहि अस्माकं विषयः वर्तते प्रत्याहारनिर्माणं। कः प्रत्याहारः? प्रत्याहारशब्दस्य अर्थः भवति संक्षेपः। प्रत्याहारशब्दस्य अर्थः अस्ति संक्षेपः। शॉर्टकट इति यद् वक्तुं शक्यते संक्षेपः। समासः वा समासोऽपि शॉर्टकट संक्षेपः एव। तत्र पाणिनिना यानि सूत्राणि महेश्वरा लब्धानि तानि एतानि। एवम् एवं सर्वं तथैव आरब्धमस्ति चिन्ता नास्ति। अस्माभिः आलोच्यमानः विषयः प्रत्याहारनिर्माणमिति। प्रत्याहारशब्दस्य अर्थः कः इति चेत् संक्षेपः। अत्र प्रत्याहारशब्दस्य यद्यपि अयम् अर्थः संक्षेपः तथापि व्याकरणशास्त्रे अस्य विशिष्टः अर्थः भवति अ, बहूनां शब्दानां अथवा प्रत्ययानां शब्दानां प्रकटनं कर्तव्यमस्ति चेत् अस्माभिः किं कर्तुं शक्यते? तत्र कश्चित् उपायः अस्ति। पाणिनिः किं करोति? यथा अ, अहम् एवं किमपि वक्तुम् इच्छामि यत् यदि अ अ इ उ ऋ एते वर्णाः स्युः ततः परम् अ इ उ ऋ वर्णः यदि सम्मुखे स्यात् तर्हि यदि अ इति वर्णात् परम् अ इति वर्णः स्यात् तर्हि द्वयोः मेलनेन आकारः भविष्यति इति किमपि कञ्चित् नियमम् अहं वक्तुम् इच्छामि। यद्वयं जानीमः यत् अत्र सवर्णदीर्घसन्धिः कर्तव्यः अस्ति। अ, परन्तु स्क्रीन शेयर नहीं हो रहा है सम। तन्नास्ति भवतु तद्गतम्।
अधुना आगतम्? आम् आम्। एवम्। अहम् एवं वक्तुम् इच्छामि, यदि अ, इ, उ एते वर्णाः सन्ति, ततः अ इ उ ऋ इति वर्णाः क्वचित् सन्ति, ततः परम् अ इ उ एते वर्णाः यदि आयान्ति, एवञ्च तत्रापि यदि अवर्णात् परम् अवर्णः आगच्छति, तर्हि द्वयोः मेलनं कुर्मः चेत् आ इति परिणामः भवति। एवमेव इ इति वर्णात् परम् इ पुनः इ वर्णः आयाति चेत् द्वयोः मेलनेन ईकारः भविष्यति इति एवं नियमः बोद्धव्यः अस्ति। एवं नियमः बोद्धव्यः चेत् मम अहं वर्णसमुदायं बोधयितुम् इच्छामि। अयं वर्णसमुदायः वर्तते, तस्मात् परम् अयं वर्णसमुदायः कदाचित् ए ओ ऐ औ इति वर्णसमुदायात् परम् अ इ उ ऋ ल ए ऐ ओ औ इति वर्णसमुदायः यदि स्यात्, तर्हि एकारस्य स्थाने अव इति आदेशः भवति। ओकारस्य ओकारस्य स्थाने अव इति ऐ, अत्र ऐ इति आदेशः भवति, अथवा ऐ इति परिणामः कर्तव्यः। अहं केवलं का समस्या अस्ति इति बोधयामि किञ्चित्। ओ इत्यस्य स्थाने अव इति परिवर्तनं कर्तव्यम् इति एवं रूपेण अहं बोधयितुम् इच्छामि। अत्र मम इच्छा का वर्तते, ए ओ ऐ औ इति वर्णेभ्यः परं यदि अ इ उ ऋ ल ए ऐ ओ औ एते वर्णाः स्युः, तर्हि एवं परिणामः कर्तव्यः इति एवं रूपेण तत्र बोधः कार्यः वर्तते। अत्र अधुना मया एते वर्णाः बोद्धव्याः चेत् किं सर्वदैव एतेषाम् उच्चारणं करिष्यामि? सर्वदैव एतेषाम् ईदृशसमुदायस्य उच्चारणं करिष्यामि? तर्हि मया तदा तदा एवं नियमस्वरूपं स्यात्। ए ओ ऐ औ इति वर्णेभ्यः परम् इ अ इ उ ऋ लृ ए ऐ ओ औ एते वर्णाः स्युः, तर्हि एकारस्य स्थाने अय, ओकारस्य स्थाने अव, ऐकारस्य स्थाने आय, औकारस्य स्थाने आव इति परिणामः भवतु, इति आदेशः भवन्तु इति ईदृशं प्रायः दीर्घं वाक्यं स्यात्। अस्य संक्षेपेण प्रकटनं कर्तुं शक्यते वा इति अस्ति अत्र विषयः, संक्षेपेण प्रकटनं। तर्हि अधुना एवं चिन्त्यताम्, अ, यद् अत्र अहं कमपि वर्णसमुदायं बोधयितुम् इच्छामि। ईदृशं मम मनसि वर्तते ए उ अ इ ऋ ल ओ औ ऐ इति एतान् वर्णान् अहं बोधयितुम् इच्छामि। मम मनसि एवम् इच्छा अस्ति यत् हरि ओम्। ओम् ओम्। कथं सम्पर्कः छिन्नः? हा, अहमत्र एतं वर्णसमुदायं बोधयितुम् इच्छामि। तदा मया किं कर्तव्यम्? अत्र मया किं कर्तव्यम्? तर्हि पाणिनिमुनिना अ- अत्र यानि सूत्राणि लब्धानि, माहेश्वरसूत्राणि, माहेश्वरसूत्रेषु येन क्रमेण वर्णाः सन्ति, ते द्रष्टव्याः। कः क्रमः वर्तते? स क्रमः द्रष्टव्यः। अत्र अयं यः अन्तिमवर्णः वर्तते, सः उपेक्षणीयः, तस्य तथा गणना न कर्तव्या। तस्य उपेक्षा सर्वदैव अन्तिमवर्णस्य उपेक्षा कर्तव्या गणनाकाले। तर्हि के वर्णाः सन्ति अत्र? अ इ उ ऋ लृ ए ओ ऐ औ, अन्तिमवर्णस्य उपेक्षा। तर्हि अनेन क्रमेण वर्णाः सन्ति। मम मनसि यः समुदायः वर्तते, सः कः? मम मनसि अयं समुदायः वर्तते। तर्हि अहं किं कर्तुं शक्नोमि? अहम् अस्य समुदायस्य
सूत्रे स्थितानां वर्णानां यः क्रमः तेन क्रमेण आयोजनं करोमि। तर्हि मम मनसि अत्र अ इ उ उ इत्यपि मया वक्तव्यमासीत्, भवतु तद् अवशिष्टमासीत्। तर्हि अस्ति अस्ति अस्ति। अ इ उ इति क्रमेण स्थापनं कर्तव्यम् आदौ। ततः परं ऋ लृ ए ओ ऐ औ इति मया किं कृतम् अधुना? सूत्रे येन क्रमेण वर्णाः सन्ति तेन क्रमेण मम मनसि स्थितः समुदायः पुनः आयोजितः। मम मनसि स्थितः समुदायः पुनः आयोजितः। अधुना अत्र यः समुदायः वर्तते तस्य प्रथमम् अक्षरम् अत्र किमस्ति? अ इति। इदं प्रथमम् अक्षरम्। यः अन्तिमः वर्णः वर्तते सः कः? सः औ वर्तते। तर्हि सः अत्र वर्तते। अत्र संक्षेपार्थं किं कर्तव्यं? प्रथमः वर्णः ग्राह्यः। प्रथमः वर्णः कः? प्रथमः वर्णः अस्ति अ इति। प्रथमः वर्णः मया गृहीतः। तदनन्तरं किं कर्तव्यं? यः अन्तिमः वर्णः वर्तते ततः परम् अव्यवहितोत्तरं, ततः परं झटिति परं संलग्नः यः अयं सूत्रस्य अन्तिमवर्णः वर्तते सः ग्राह्यः। तर्हि अहम् अधुना चकारं गृह्णामि। तर्हि एवं रूपेण अत्र अच् इति एकः शब्दः निर्मितः। किं कृतं? मनसि स्थितस्य समुदायस्य तत्र स्थितानां वर्णानां माहेश्वरसूत्रे येन क्रमेण वर्णाः सन्ति तेन क्रमेण आयोजनं कृतम्। अधुना अत्र यः प्रथमः वर्णः वर्तते सः अत्र द्रष्टव्यः, अयम् अस्ति। तर्हि सः ग्राह्यः। अयम् आदिः इति वक्तव्यम्। अ कः अस्ति? आदिः। अ आदिः अस्ति, आदिवर्णः। एवञ्च अयं यः अन्तिमवर्णः भवति तस्य नाम, अन्तिमवर्णस्य सूत्रे स्थितस्य अन्तिमवर्णस्य नाम विचित्रमस्ति। एवं प्रसिद्धं तथा न भवति, भवतु, परन्तु एवं रूपेण नाम वर्तते। तर्हि अत्र किम् आयातम् इति चेत् अन्तिमवर्णस्य नाम इत् इति। इत् इति संज्ञा वर्तते। भवतु एवं। तर्हि अयम् आदिवर्णः, अयं च इत् वर्णः। मम मनसि स्थितः यः समुदायः सः अत्र अस्ति। तस्य अन्ते स्थितः अयम् इत् वर्णः। तर्हि आदिः अन्तिमः इत् वर्णः। तर्हि अत्र किं कर्तव्यम्? आदिः ग्राह्यः। आदिः अन्तेन यः अन्ते भवति सः अन्त्यः। इदम् अत्र बोद्धव्यम्। अन्ते भवः, यः अन्ते विद्यते सः अन्त्यः। अन्ते भवः, अन्ते विद्यते सः अन्त्यः। तर्हि यः अन्ते इत् अस्ति, अन् अन् अत्र वस्तुतः एवम् अस्ति। अन्त्यः इत्, अन्ते विद्यमानः इत्। अयम् अन्ते विद्यमानः इत् अस्ति। तस्मात् अन्ते विद्यमानः अन्त्यः, अन्त्यः इत् अस्ति। तर्हि यदि अन्त्यशब्दस्य तृतीयां करोमि अन्त्येन, तर्हि इत् शब्दस्य तृतीया का भवेत् इति चेत् इता इति तृतीया भवेत्। तर्हि अन्त्येन इता इति शब्द इति तृतीया लभ्यते। तर्हि अत्र अहं लिखामि अन्त्येन इता। आदिः अन्त्येन इता योजनीयः इति। योजनीयः भवतु अथवा योजनीयः अथवा भवतु अथवा भवति इति किमपि एकं क्रियापदम् आवश्यकं। तर्हि
आदिः अन्त्येन इता योजनीयः अन्त्येन इता भवति चेत् एवं रूपेण अच् इति निर्माणं भवति। अच् इति निर्माणं जातम्। अच् इति किमस्ति इति चेत् अच् अस्ति संज्ञा। काचित् संज्ञा अस्ति। संज्ञा संज्ञा अर्थात अच् इति एकं नाम अस्माभिः निर्मितम् अधुना। किमिदं धवल एव दृश्यते। भवतु अ, यद्वा भवतु तत्र तेन किमपि तथा। तर्हि का समस्या? तत्र इत् इति सर्वेषां सूत्राणाम् अन्तिमवर्णस्य नाम अस्ति वा? सर्वेषु सूत्रेषु यः अन्तिमः वर्णः भवति तस्य नाम भवति इत्। सर्वत्र एवम् एवम्। चतुर्दश सूत्रेषु यः अन्तिमः वर्णः तदपि तद्विषयेपि आलोचना वर्तते। इत् कस्य नाम भवति इति विषये सविस्तरम् आलोचनम् अग्रे भविष्यति। अत्र सूत्रस्य अर्थः प्रत्याहारः कथं निर्मीयते इति विषये आलोचना वर्तते। तस्मात् इति विषये सविस्तरम् आलोचनम् अग्रे भविष्यति। अधुना इत् इति एकं अच् इति एकं नाम वर्तते। अच् इति एकं नाम संज्ञा। तर्हि यदि संज्ञा अस्ति तर्हि संज्ञिनः के इति प्रश्नः भवति। संज्ञा संज्ञिनः के इति प्रश्नः। तर्हि यः आदिः वर्तते तम् आदाय तस्यापि ग्रहणं कर्तव्यं। ततः परं यः अन्तिमः इत् वर्णः वर्तते तावत्पर्यन्तं गणना कर्तव्या। तर्हि अ इ उ ऋ ल ए ओ ऐ औ एवं गणना कृता। अन्तिमस्य ग्रहणं न कर्तव्यम्। इत् वर्णस्य गणनायां ग्रहणं न कर्तव्यम्। तत्र एकम् उदाहरणं वदामि। यथा जलमानय इति उक्तं। स च सेवकः गत्वा जलम् आनयति। जलम् आनीतं परन्तु सः किं करोति? जलस्य कृते किमपि एकं पात्रं गृह्णाति। तस्मिन् पात्रे जलं संस्थाप्य आनयति। जलाहरणपात्रं गृहीत्वा तेन पात्रेण जलम् आनयति। अधुना अहं जलं पिबामि। यदा जलं पिबामि तदा तेन यस्मिन् चषके जलं स्थापितं तं चषकं न पिबामि अहं। केवलं जलमेव पिबामि। चषकं बहिरेव स्थापयामि। यथा स्थालिकायां भोजनं क्रियते परन्तु यद् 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 अन्नं स्थालिकायां वर्तते तस्यैव भोजनं क्रियते सेवनं क्रियते। स्थालिका बहिरेव वर्तते। स्थालिकां न कोऽपि खादति। तद्वदत्र एते इत्वर्णाः चषकसदृशाः स्थालिकासदृशाः सन्ति। अ, ग्रहणकाले ग्रहणम् अथवा अत्र भोजनं ग्रहणं तर्हि ग्रहणकाले गणनाकाले इत्वर्णानां गणना न कर्तव्या इति नियमः मनसि निधेयः। तर्हि इत्वर्णानां गणना न कर्तव्या। तर्हि गणना क्रियते चेत् अत्र या गणना अस्माभिः कर्तव्या वर्तते तत्र कथं गणनीयम्? अ इ उ ऋ ल ए ओ ऐ ऐ औ चकारं यावत् अन्तिमः कः वर्णः वर्तते? चकारः। अच् इति संज्ञायां चकारः अन्तिमः वर्तते। ततः पूर्वं यः स्थितः वर्णः तावत्पर्यन्तं गणना कर्तव्या। मध्ये स्थिताः इत् संज्ञकाः उपेक्षणीयाः इति एवं। तर्हि आदिः अन्तेन इता सह योजितः चेत् एवं संज्ञा निर्माणं भवति। एवं संज्ञा यदि अस्ति तर्हि तस्याः संज्ञायाः संज्ञिनः के इति चेत् संज्ञायां यः आदिवर्णः वर्तते अयम् अयम् आदिः यः अन्त्यः इत् वर्तते तेन सह यदि एवम् उच्चारितः तर्हि स्वस्य अयम् आदिः स्वस्य अपि संज्ञा भवति। एवञ्च अ इत्यतः आरभ्य इत् संज्ञकं यावत् मध्यगाः मध्ये ये वर्तन्ते मध्ये तिष्ठन्ति मध्ये गच्छन्ति ते मध्यगाः। तर्हि मध्यस्थितानां मध्यगानाम् अपि संज्ञा भवति। तर्हि अकारात् चकारं यावत् मध्ये स्थितानां
एवञ्च स्वस्यापि अकारः स्वस्यापि संज्ञा भवति तदा अत्र संज्ञिनः के इति चेत् अ इ उ ऋ लृ ए ओ ऐ औ इति संज्ञिनः सन्ति। तर्हि अच् इति संज्ञा एते संज्ञिनः। एवं रूपेण अहं तत्र एकः वास्तविकम् एकं स्थलम् आगमिष्यति तदिदं यत् इ उ किमिदं भवति भोः सर्वदैव परिवर्तनं कर्तव्यं भवति किमपि चिन्तनीयमस्ति भवतु अ इ उ ऐन इ उ ऋ लृ इति वर्णेभ्यः अनन्तरं यदि अ इ उ ऋ लृ अयमेव समुदायः ऋ लृ यदि स्यात् तर्हि इकारस्य स्थाने यकारः भवति उकारस्य स्थाने वकारः भवति अग्रे इदं सूत्रमस्ति तद्विषये किं जातम् समस्या उत्पन्न वकारस्य द्वयोः अनयोः भवति उकारस्य वकारः भवति ऋकारस्य स्थाने अर् भवति लकारस्य स्थाने नैव अर्ण र भवति लकारस्य स्थाने ल भवति इति एवं रूपेण परिवर्तनं भवति तर्हि अत्र एकं स्थलम् आयाति ईदृशसमुदायः अस्ति ततः परम् अयं समुदायः अस्ति चेत् तर्हि अधुना मम किं कार्यम् अमुं समुदायं प्रकटयितुम् इच्छामि कथं प्रकटनीयः संक्षेपेण तर्हि अ, अत्र येन क्रमेण वर्णाः सन्ति तेन क्रमेण आयोजनं करोमि तत् तेनैव क्रमेण अस्ति अत्र यः समुदाये तेन क्रमेण यः प्रथमः वर्णः अयं भवति आदिः अयम् आदिः इति इष्टसमुदाये यः प्रथमः वर्णः सः आदि तादृशः वर्णः अत्र कः अस्ति अयम् इकारः अस्ति स अधुना आदिः वर्तते अन्यथा सूत्रे सः आदिर्नास्ति अस्मिन् सूत्रे ई वर्णः न आदिः तर्हि आदिः कुत्र वर्तते मम मनसि स्थितः समुदायः सम्यक् आयोजितः चेत् तत्र अयम् आदिः अस्ति तर्हि अयमेव अत्र आदिः इति ग्राह्यः भवतु ततः परं क्रमेण अहम् अन्तिमवर्णं यावत् गच्छामि मम मनसि स्थितसमुदायस्य अन्तिमः वर्णः लकारः स च अयम् तर्हि तर्हि इ लु इति स्थितस्य समुदायस्य वर्णद्वयम् आगतम् अधुना अयम् इकारः ग्राह्यः आदिवर्णः ग्राह्यः इ इति ततः परं किं कर्तव्यं मम मनसि यः समुदायः वर्तते तादृशः अन्तिमवर्णः अयम् अस्ति ततः समीपे अनन्तरं यः इत् वर्णः अस्ति अयं भवति अन्त्यः इत् अन्त्यः इत् ग्राह्यः तेन अन्त्येन इता सह आदिः लिखितः चेत् इक् इति निर्माणं भवति तर्हि इक् इत्यस्य कः अर्थः तर्हि तस्य अर्थः इ उ ऋ लृ इति अर्थः भवति तर्हि इक् इति संज्ञा इ इ उ ऋ लृ इति एते संज्ञिनः इक् इति संज्ञायाः अर्थाः तर्हि अयम् आदिः अत्र अयम् आदिः मध्यगानां मध्ये स्थिताः उ ऋ लृ इति वर्णाः एवञ्च स्वस्य अपि संज्ञा भवति इत् वर्णानां ग्रहणं न क्रियते इत् वर्णाः न गणनीयाः इति अस्ति स्थितिः तर्हि अत्र किं जातम् इति चेत् प्रत्याहार अयम् अयं यः शब्दः निर्मितः संक्षिप्तः सः भवति प्रत्याहारः अस्माकम् अद्यतनः विषयः वर्तते प्रत्याहार निर्माणं तर्हि
अत्र अयं भवति प्रत्याहारः। प्रत्याहारशब्दस्य अर्थः कः इति चेत् संक्षेपः। तर्हि अधुना कः संक्षेपः लब्धः इति चेत् मया एतावान् समुदायः प्रकटनीयः आसीत्, परन्तु तदर्थं केवलम् इक् इत्येव एतावता मम कार्यं सिद्धम्। मया अ इ उ ऋ लृ ए ओ ऐ औ इति एतावान् समुदायः यत्र नववर्णाः सन्ति, नवानां प्रकटनं कर्तव्यमासीत्, परन्तु तत्स्थाने अहं केवलम् अच् इति वदामि, एवञ्च एतेषां बोधं कारयितुं शक्नोमि। तर्हि अच् इति अस्ति संक्षेपः। तद्वत् यदि अहम् अत्र वयं जानीमः सर्वाणि व्यञ्जनानि सन्ति, आदौ स्वराः ततः परं व्यञ्जनानि। तर्हि अहं सर्वाणि व्यञ्जनानि बोधयितुम् इच्छामि। तर्हि सर्वाणि व्यञ्जनानि बोधनीयानि चेत् अहं किं कर्तुं शक्नोमि? व्यञ्जनानां प्रथमः वर्णः अस्ति हकारः। सर्वेषां व्यञ्जनानाम् अन्तिमं व्यञ्जनं किम् अस्ति? अत्रापि हकारः वर्तते, अन्तिमं व्यञ्जनं। ततः परं यः इत् वर्णः सः कः? स च लकारः। तर्हि अयमस्ति ल इति वर्णः। तर्हि आदिवर्णः ह इति ग्राह्यः, तेन सह ल इति लेख्यं, तर्हि हल् इति जातम्। तर्हि हकारम् आरभ्य लकारम् अन्तिमम् इत् वर्णं यावत् अहं यदि प्रथमस्य ग्रहणं कृत्वा अस्य उच्चारणं करोमि चेत् प्रथमं हकारम् आरभ्य लकारं यावत् इत्संज्ञकं लकारं यावत् मध्ये स्थिताः सर्वे वर्णाः एवं च उच्चारितः हकारः इति सर्वेपि तस्य अर्थाः भवन्ति, संज्ञिनः भवन्ति। हल् अत्र एका समस्या भवितुमर्हति मान्याः। अत्र तु हल् इति एकं सूत्रमपि वर्तते। तर्हि कदा हल् इत्यस्य अयमर्थः ग्राह्यः हकारः एव, अथवा कदा हल् इत्यस्य सर्वे वर्णाः ग्राह्याः? सामान्यतः हल् इति एकस्यैव सूत्रस्य एवं रूपेण पृथक् ग्रहणं तथा आवश्यकं न भवति। यदा यदा हल् उच्चार्यते तदा तदा सामान्यतः अयमेव हल् प्रत्याहारः एव हल् उच्चार्यते इति अत्र बोद्धव्यम्। अहम् अधुना इतोपि वयं किञ्चित् प्रत्याहारः निर्मातुं शक्याश्चेत् इतोपि केषाञ्चित् प्रत्याहाराणां निर्माणं कुर्मः एव। यथा अहं वर्गतृतीयव्यञ्जनानि बोधयितुम् इच्छामि। वर्गे यानि तृतीयव्यञ्जनानि सन्ति, वर्गे तृतीयव्यञ्जनानि कानि इति चेत् अत्र एते वर्गाः एवञ्च तृतीयवर्गस्थिताः तृतीयवर्णाः क ग ज ड द ब, ग ज ड द ब इति सन्ति। अधुना अत्र यदि माहेश्वरसूत्राणि पश्यामः तर्हि कुत्र गतम्? एवं माहेश्वरसूत्राणि पश्यामः। अत्र कुत्र सन्ति? क ग, अत्र ग वर्तते, ग ज ड द ब अत्र सन्ति। तर्हि अहं केवलं वर्गस्य तृतीयव्यञ्जनानि बोधयितुम् इच्छामि। तर्हि मया किं कर्तुं शक्यं? तर्हि तस्मिन् समुदाये मम मनसि समुदायः कः वर्तते? ग ज ड द ब। अयं क्रमः किमर्थम् इति चेत् प्रथमवर्गस्य तृतीयव्यञ्जनं, द्वितीयवर्गस्य प्रथमवर्गस्य तृतीयं, द्वितीयवर्गस्य तृतीयं, तृतीयवर्गस्य तृतीयं, चतुर्थवर्गस्य तृतीयं, पञ्चमवर्गस्य तृतीयं। तर्हि अहं क्रमेण अनेन क्रमेण स्थापितवान्। तत्र कारणं किम् इति चेत् तथैव वर्गाः सन्ति, अतः मया वर्गक्रमेण एते वर्णाः अत्र आनीय स्थापिताः। परन्तु पाणिनिना लब्धेषु माहेश्वरसूत्रेषु एते वर्णाः तेनैव क्रमेण न सन्ति। वयमत्र गत्वा यदि पश्यामः तर्हि गकारः मध्ये वर्तते, जकारः प्रथमम् अस्ति, तर्हि अत्र तु तेन क्रमेण न सन्ति। तर्हि किं कर्तव्यं भवति मया? येन क्रमेण माहेश्वरसूत्रेषु एते वर्णाः सन्ति तेन क्रमेण मया आयोजनीयाः। मम मनसि स्थितः समुदायः ज ब ग ड द, ज ब ग ड द इति कृतः। अधुना अत्र यः आदिवर्णः सः अत्र आदिवर्णः वर्तते। तर्हि आदिः, अयम् आदिः, अत्रापि आदिः जातम्। तर्हि
अयम् आदिः ग्राह्यः, आदिः, आदिः ग्राह्यः। मम मम मनसि स्थिते समुदाये दकारः अन्तिमः वर्तते, स च अत्र अन्तिमः वर्तते। ततः समीपं, ततः उत्तरं समीपे, अत्यन्तं समीपे कः इत्वर्णः? शकारः। तर्हि शकारः भवति अन्त्यः इत्। गकारः आदिः, क्षम्यतां, जकारः आदिः, शकारः इत्, अयं यः इत् अस्ति सः अन्त्यः इत् अस्ति। तर्हि अनेन अन्त्येन इता सह यदि आदिमम् उच्चारयामि, आदिवर्णम् उच्चारयामि, तर्हि अहं किं प्राप्नोमि? जश् इति, हाँ, शब्दं प्राप्नोमि। जश् इति किमस्ति? एका संज्ञा अस्ति। तर्हि संज्ञिनः के इति चेत् जकारम् आरभ्य, जकारम् आरभ्य अथवा जकारात् अंतिमम् इत्वर्णं यावत् मध्ये ये सन्ति, मध्यगाः, मध्यगाः त्रयः, चत्वारः सन्ति। ब, ग, ड, द इति मध्यगाः। जकारः, जकारश्च इति पञ्च संज्ञिनः भवन्ति। तस्मात् अत्र मम संज्ञिनः के इति चेत् ज, ब, ग, ड, द इति एते मम संज्ञिनः सन्ति इति अस्ति अत्र संक्षेपः। तर्हि माहेश्वरसूत्राणां कः उपयोगः चेत् एवं रूपेण संक्षेपेण वर्णबोधनार्थं प्रत्याहारनिर्माणं, संक्षेपेण प्रत्याहारनिर्माणार्थम् एतेषां सूत्राणाम् उपयोगः पाणिनिना क्रियते। यथा अहं केवलम् अ इ उ इति वर्णत्रयस्यैव बोधं कारयितुम् इच्छामि, तर्हि अहं किं कर्तुं शक्नोमि? मम हस्ते कः उपायः? तर्हि अहम् अ इ उ, अ इ उ इति वर्णाः मया बोद्धव्याः सन्ति। तर्हि प्रथमः वर्णः अ, तत्समुदायस्य अन्ते यः इत्संज्ञकः सः च नकारः, तर्हि अहम् अण् इति कर्तुं शक्नोमि। आदिवर्णः अकारः, समुदायस्य अन्ते विद्यमानः इत्संज्ञकः णकारः, द्वयोः मेलनं करोमि। आदिः अन्तेन इता सह स्थापितः चेत् अत्र अण् इति प्रत्याहारः निर्मितो भवति। तर्हि तस्य अर्थः कः इति चेत् अ इ उ इति इति अर्थः भवति। तर्हि अण् केवलं इ उ इति अनयोः बोधमिच्छामि, तर्हि अण् इण् इति अपि भवितुमर्हति, अच् भवितुमर्हति, हल् इति भवितुमर्हति। तस्मात् एतानि माहेश्वरसूत्राणि येषाम् अन्ते स्थिताः वर्णाः, येषाम् अन्ते इत्संज्ञकवर्णाः सन्ति, येषाम् अन्त्याः इतः। तत्र एकं वाक्यं यदि लघुसिद्धान्तकौमुदी पठ्यते, तत्र येषाम् अन्त्याः इति वाक्यम् आयाति। अन्त्याः इतः, अर्थात् एतेषां सूत्राणाम् अन्ते स्थिताः अन्त्याः इत्संज्ञकाः सन्ति। अणादि संज्ञार्थानि इति लिखितमस्ति। अनादि संज्ञार्थानि, एतानि सूत्राणि किमर्थानि इति चेत् अण् आदि संज्ञा निर्माणार्थम्। अण् आदि संज्ञा, संज्ञा, अणादि संज्ञा, अनादि संज्ञा अर्थः प्रयोजनं येषां तानि अणादि संज्ञार्थानि एतानि सूत्राणि सन्ति इति तत्र पंक्तिः वर्तते। अणादि संज्ञार्थानि लण् मध्ये त्वित् संज्ञकः, अकार हकार आदिषु अकारः उच्चारणार्थः, हकार हकारः आदिः येषां ते हकारादयः, हकारे विद्यमानः अकारः उच्चारणार्थः वर्तते। लण् इति सूत्रे यः अकारः न केवलम् उच्चारणार्थं, स तु इत्संज्ञकः अपि वर्तते। हकारादिषु अकारः उच्चारणार्थः इति एवं रूपेण लघुसिद्धान्तकौमुद्यां एतानि सूत्राणि लिखितानि सन्ति। तत्र अधः एवम् इदं लिखितमस्ति। तर्हि अद्यतनः अस्माकम् अयं विषयः अस्ति। स्वामीजी, तत्र एकः बिन्दुः वर्तते। तत्र यथा इ उ